नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। प्रार्थनया आरम्भः भवतु। शक्तिः रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। अवधिः पंचम्यर्थः। कारक पंचम्याः अवधिः अर्थः वर्तते। पूर्ववत् अत्रापि प्रश्नः स्यात् अपादाने अर्थे पंचमी विभक्तिः विधीयते चेत् अवधेः पंचम्यर्थत्वं कथम् आयाति? तर्हि उच्यते सत्यम्, अपादाने अर्थे पंचमी विभक्तिः विधीयते, किन्तु अपादानं नाम किम्? ध्रुवम् अपाये अपादानम् इति सूत्रं वर्तते अपादान संज्ञा विधायकम्। तत्र अपाये विश्लेष हेतु क्रियायां साध्यायां ध्रुवम् अवधिभूतं कारकम् अपादान संज्ञकं भवति इति सूत्रस्य अर्थः। इतः पूर्वम् अत्र सूत्रे ध्रुव पदार्थः चलम अचलम वा विवक्षितं वर्तते। लोके तु ध्रुव पदार्थः उदासीनः, अर्थात् उदासीनः कः भवति? यः क्रियारहितः भवति सः उदासीनः इति कथ्यते। एवञ्च लोके ध्रुव पदार्थः क्रियारहितः, अत्र तु ध्रुव पदार्थः चलम अर्थात् क्रिया विशिष्टः अपि ध्रुव पदार्थः विवक्षितो वर्तते। क्रियारहितः अपि ध्रुव पदार्थः विवक्षितः वर्तते। लोकेन अत्र साम्यं केवलम् इदमेव वर्तते, लोके यथा ध्रुव पदार्थः क्रियारहित एव विवक्षितः तद्वत् अत्र सूत्रे ध्रुव पदार्थः विश्लेष हेतु क्रिया अनाश्रयः विवक्षितः। विश्लेषो नाम विभागः, विभागजनक क्रिया अनाश्रयः यदि चलं ध्रुवं भवति अचलं वा ध्रुवं भवति
तर्हि तस्य अपादान संज्ञा अनेन सूत्रेण विधीयते। अतएव भर्तृहरिणा अपाये यद उदासीनम चलम वा यदि वा चलम ध्रुवमेव तदावेशात् तदापादानमुच्यते। अयं भावः अपाये विश्लेष हेतु क्रियायां साध्यायां यत् चलम अचलम उदासीनम उदासीनम इत्यनेन कारिकायां ध्रुव पदार्थः उच्यते। तर्हि अपाये विश्लेष हेतु क्रियायां यत् उदासीनं ध्रुवं कीदृशं चलम अचलम वा यद् ध्रुवं वर्तते अवधिभूतं तत् अपादान संज्ञकं भवति। इदानीम् अचलस्य ध्रुवत्वं तु लोकानुभवेन अवगन्तुं शक्यते। चलस्य ध्रुवत्वं कथमस्ति? तत्र हेतुमाह अतदावेशात्। चलस्य ध्रुवत्वे कारिकायां हेतुमाह अतदावेशात्, अर्थात विभागजनक क्रियानाश्रयत्वात् चलमपि ध्रुवं भवितुम् अर्हति। तर्हि अपाये यद् उदासीनं चलं वा यदि वा चलं ध्रुवम् एव अतदावेशात्। अतदावेशात् इत्यत्र पंचमी वर्तते खलु। तर्हि चलस्य ध्रुवत्वे अयं हेतुः। चलं ध्रुवम् अतदावेशात्। अतदावेशात् इत्यस्य अर्थः विश्लेष हेतु क्रियानाश्रयत्वात् चलमपि ध्रुवं भवति। तादृशस्य ध्रुवस्य चलस्य ध्रुवस्य अचलस्य वा ध्रुवस्य अपादान संज्ञा भवति। चलमपि यदि ध्रुवं वर्तते, चलमपि यदि विभागजनक क्रियानाश्रयः वर्तते, तर्हि तस्यापि अपादान संज्ञा अभिप्रेता वर्तते। एवंच इदानीं क्रमेण उदाहरणम्। अपादान पद अपादानत्वं नाम किं? तर्हि विश्लेष हेतु क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम् अपादानत्वं। यथा ग्रामादायाति इत्यत्र आंग पूर्वक इण धातोः अर्थः विभागानुकूलो व्यापारः। प्राचीनानान्वये नवीनानान्वये संयोगानुकूल व्यापारः। संयोगः धात्वर्थः वर्तते, विभागः धात्वर्थः नास्ति। किन्तु संयोगानुकूल व्यापारेण जन्यः यथा संयोगः वर्तते तद्वत् विभागोऽपि अस्ति। तर्हि अत्र विश्लेष अर्थात विभाग जनक क्रिया संयोगानुकूल व्यापारात्मिका क्रिया। तादृश क्रियायाः अनाश्रयः ग्रामः वर्तते। एवंच विभागाश्रयोऽपि ग्रामः वर्तते। तर्हि ध्रुवम् अपाये अपादानम् इति सूत्रेण कस्य अपादान संज्ञा क्रियते? विभागाश्रयोर्मध्ये, विभागः दुष्टः भवति खलु, विभागाश्रयोर्मध्ये यः विभागजनक क्रियायाः अनाश्रयो भवति तस्य अपादान संज्ञा भवति। ध्रुवम् अपाये अपादानम् इति सूत्रेण विभागाश्रयोर्मध्ये यः विभागजनक क्रियायाः अनाश्रयो भवति तस्य अपादान संज्ञा ध्रुवम् अपाये अपादानम् इति सूत्रेण भवति इति अस्माभिः सारांशः प्राप्तः। एवं खलु अपादानत्वं नाम विश्लेष हेतु क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वं। तर्हि विश्लेषः दुष्टः भवति। विश्लेषो नाम विभागः, विभागः दुष्टः भवति। तर्हि देवदत्तः ग्रामादायाति यथा
उत्तर देश संयोगानुकूल व्यापारजन्यः विभागः ग्रामनिष्ठः वर्तते तद्वत् देवदत्तनिष्ठोऽपि अस्ति। एवञ्च विभागाश्रयौ अत्र द्वौ स्तः, देवदत्तः ग्रामः। तयोर्द्वयोः विभागाश्रयोर्मध्ये यः विभागजनक क्रियानाश्रयः भवति तस्यैव अपादान संज्ञा। तर्हि विभागाश्रयत्वं तु उभयोः वर्तते। ग्राम देवदत्तयोः विभागाश्रयत्वम् अस्ति, किन्तु देवदत्तः विभागजनक क्रियाश्रय एव वर्तते, अनाश्रयः नास्ति। तस्मात् ग्रामस्यैव अपादान संज्ञा भवति। तर्हि यत्र अपादान संज्ञा भवति तत्र स्थले अस्माभिः किं दृष्टं, यत् विभागाश्रयः स स्यात् एवञ्च विभागजनक क्रियायाः अनाश्रयः स्यात्, अथ च विभागः धात्वर्थः न स्यात्। ग्रामाद् आयाति इत्यत्र आङ् उपसर्ग पूर्वक इण धातोः कः अर्थः, कुलव्यापारः, तत्र विभागः धात्वर्थः न वर्तते। एवञ्च विभागः यत्र धात्वर्थः न भवति तादृश स्थले एव अपादान संज्ञा भवति। यत्र तु विभागः धात्वर्थः वर्तते तत्र अपादान संज्ञा न भवति, तत्र तु कर्म संज्ञैव भवति। यथा खगाः वृक्षं त्यजन्ति, खगाः वृक्षं त्यजन्ति, अत्र त्यज धातोः विभागानुकूल व्यापारः अर्थः। एवञ्च अत्र विभागः विभागाश्रयत्वं वृक्षे वर्तते खलु, एवञ्च विश्लेष हेतु विभाग हेतु क्रियानाश्रयत्वमपि अस्ति वृक्षे, अस्ति न वा? एवञ्च विभागाश्रयत्वं विश्लेष हेतु क्रियानाश्रयत्वं विभागे वर्तते, तथा वृक्षे वर्तते, तथापि वृक्षस्य अपादान संज्ञा न भवति। कुतः? अपादान संज्ञा अन्यत्र सावकाशा वर्तते। कुत्र? यत्र विभागः धात्वर्थः न वर्तते। ग्रामादायाति, वृक्षात् पर्णं पतति इत्यादि स्थले अपादान संज्ञा सावकाशा वर्तते। कर्म संज्ञा च अन्यत्र सावकाशा, ग्रामं गच्छति इत्यादि स्थले यत्र विभागः धात्वर्थः न वर्तते, विभागस्य धात्वर्थत्वाभावात् विभागस्य धात्वर्थ फलत्वं नास्ति, तादृश स्थले कर्म संज्ञा सावकाशा वर्तते। एवञ्च उभयोः संज्ञयोः सावकाशत्वात् अत्र एकत्र खगाः वृक्षं त्यजन्ति इत्यत्र वृक्षे अपादान संज्ञापि प्राप्ता, कर्म संज्ञापि प्राप्ता, तत्र परत्वात् कर्म संज्ञैव भवति, अपादान संज्ञा न भवति। अतः वृक्षाः खगाः वृक्षां त्यजन्ति इति प्रयोगः। तर्हि अपादान संज्ञा स्थले अस्माभिः किं किं दृष्टं, विभागाश्रयस्य अपादान संज्ञा भवति, किन्तु सः विभागः धात्वर्थः न स्यात् इति एकम्। द्वितीयं विभागाश्रयः धात्वर्थ विभागजनक क्रियायाः आश्रयः न भवेत्। तर्हि एतादृश स्थले अपादान संज्ञा भवति। यत्र विभागाश्रयत्वमपि अस्ति, विभागजनक क्रियाश्रयत्वमपि वर्तते, तस्य तु अपादान संज्ञा न भवति। यथा देवदत्तः, देवदत्तः ग्रामादायाति इत्यत्र देवदत्ते विभागाश्रयत्वम् अस्ति न वा? अस्ति। एवञ्च विभागजनक क्रियाश्रयत्वमपि वर्तते, अतः देवदत्तस्य कर्तृसंज्ञा न भवति, अपादान संज्ञा न भवति, अपितु कर्तृसंज्ञैव भवति। तर्हि अपादान संज्ञा कुत्र स्यात्? यत्र धात्वर्थ फलं विभागः न स्यात्, एवञ्च धात्वर्थः विभागः न स्यात्, तादृश विभागाश्रयस्य विभागजनक क्रियानाश्रयस्य च कारकस्य अपादान संज्ञा भवति
इति अवगतम्। तर्हि अत्र अपादान लक्षणं विभागजनक क्रियानाश्रयत्वे सति विभागाश्रयत्वम् अपादानत्वम् इति अपादान लक्षणं जातम्। अश्वात् पतति इत्यत्र पत धात्वर्थः अत्र प्राचीन नवीनयोर मध्ये भेदः वर्तते। विभागजनक संयोगानुकूलो व्यापारः, विभागजनक संयोगानुकूलो व्यापारः पतधात्वर्थः इति प्राचीनानां मतम्। प्राचीनानान्नये विभागः धात्वर्थः न वर्तते। प्राचीनानान्नये विभागः धात्वर्थः न वर्तते। नवीनानान्नये तु विभागोऽपि धात्वर्थः अस्ति। अतएव परमलघुमञ्जूषायां पतधात्वर्थः विभागजनक संयोगः इति उक्तम्। तर्हि तेषान्नये अपादानत्व लक्षणं भिन्नं भवति। भिन्नम् इत्युक्ते प्रकृत धातुपात विभागजनक व्यापारानाश्रयत्वे सति प्रकृत धात्वर्थ विभागाश्रयत्वम् अपादानत्वम्। प्रकृत धात्वर्थ विभाग जनक क्रियानाश्रयत्वे सति प्रकृत धात्वर्थ विभागाश्रयत्वम् अपादानत्वम्। एवं खलु इति नव्यानान्नये अपादानत्व लक्षणम्। प्राचीनानान्नये विभागजनक संयोगानुकूलः व्यापारः किन्तु विभागः धात्वर्थः न वर्तते। अतः एतेषान्नये केवलं विभागजनक व्यापारानाश्रयत्वे सति विभागाश्रयत्वं, विभागे धात्वर्थत्व विशेषणं प्राचीनानान्नये न वर्तते इति प्राचीन नवीनयोः अपादानत्व लक्षणस्य भेदः वर्तते। नव्यानान्नये खगाः वृक्षं त्यजन्ति इत्यत्र क्लेशः स्यात्। यतोहि वृक्षे विभागजनक क्रियानाश्रयत्वं वर्तते, एवंच प्रकृत धात्वर्थ विभागाश्रयत्वमपि अस्ति। तथा च अपादान संज्ञा स्यात्। किन्तु अपादान संज्ञा कुतो न भवति? यतोहि अत्र कर्म संज्ञापि विभागाश्रयत्वेन कर्म संज्ञापि प्राप्ता वर्तते, अपादान संज्ञापि प्राप्ता वर्तते। तत्र अपादानम् उत्तराणि कारकाणि बाधन्ते परत्वात् इति नियमेन अपादान संज्ञां बाधित्वा अत्र कर्म संज्ञैव भवति। प्राचीनानान्नये तु अत्र बाध्य बाधक भावः न करणीयः। यतोहि कर्म तेषान्नये विभागः धात्वर्थ एव नास्ति, विभागः धात्वर्थ एव नास्ति। तस्मात् प्राचीन नवीनयोः मते अपादानत्व लक्षणे भेदः वर्तते। इदानीं प्राचीनानां रीत्या अयं ग्रन्थः योजनीयः। अतः प्राचीनानान्नये अपादानत्व लक्षणं भवति विभागजनक क्रियानाश्रयत्वे सति विभागाश्रयत्वम्। अत्र यदि विशेषणं न दीयते, सत्यन्तं न दीयते, केवलं विभागाश्रयत्वम् अपादानत्वम् इदमेव लक्षणं स्यात्। तथा सति कर्तरि अतिव्याप्तिः। विभागाश्रयत्वं देवदत्तः ग्रामादायाति इत्यत्र विभागाश्रयत्वं देवदत्तेऽपि वर्तते। अतः देवदत्तस्यापि अपादान संज्ञा स्यात्। अत्र तु कर्तृसंज्ञा एव अपादान संज्ञायाः बाधिका स्यात् इति वक्तुं न शक्यते। कुतः? यदि विभागाश्रयत्वम् अपादानत्वं वर्तते चेत् अन्य व्यापाराश्रयत्वेन यत्र विभागाश्रयत्वं नास्ति तादृशस्थले कर्तृसंज्ञा सावका सा। यदि विभागाश्रयस्यापि कर्तृसंज्ञा एव स्यात् तर्हि इदानीं ध्रुवमपाये अपादानम् इति सूत्रं निरवकाशं स्यात्। अतः विशेषणांश दानाभावे ध्रुवमपाये अपादानम् इति सूत्रं स्वतन्त्रः कर्ता इति सूत्रस्य अपवादभूतं सूत्रं स्यात्। अतः यद्यपि परत्वात् कर्तृसंज्ञा प्राप्नोति तथापि
अपवादत्वात् कर्तृसंज्ञां बाधित्वा अपादान संज्ञा एव स्यात्। तद्दोषवारणाय विभागजनक क्रियानाश्रयत्वम् इति विशेषणं दातव्यम्। इदानीं देवदत्ते विभागाश्रयत्वस्य सत्त्वेपि विभागजनक क्रियाश्रयत्वमेव वर्तते, विभागजनक क्रियानाश्रयत्वं नास्ति। अतः कर्तृसंज्ञा एव भवति, अपादान संज्ञा न भवति। अत्र अपादान संज्ञा वारणाय यदि विभागजनक क्रियानाश्रयत्वम् इत्येव उच्यते, विभागजनक क्रियानाश्रयत्वम् इत्येव उच्यते, विभागाश्रयत्वं नोच्यते, तथा सति विद्यालयात् ग्रामं गच्छति, विद्यालयात् ग्रामं देवदत्तः विद्यालयात् ग्रामं गच्छति इत्यत्र यथा ग्रामस्य कर्मसंज्ञा भवति तदवत् विद्यालयस्यापि कर्मसंज्ञा स्यात्। यतोहि अत्र केवलं विभागजनक क्रियानाश्रयत्वम् अपादानत्वम् इत्येव उच्यते। तर्हि विभागजनक क्रियानाश्रयत्वं यथा ग्रामे वर्तते तदवत् विभागजनक क्रियानाश्रयत्वं विद्यालयेपि अस्ति। अतः विद्यालयस्यापि कर्मसंज्ञा स्यात्। अथवा किम किम एवं उभयथापि आचार्याः वक्तुं शक्यते। यदि ग्रामात् विद्यालयं गच्छति चेत् विद्यालयस्य अपादान संज्ञा, यदि विद्यालयात् ग्रामं गच्छति चेत् ग्रामस्य अपादान संज्ञा। मम अयम् अभिप्रायः कर्मणि अतिव्याप्ति स्यात्। कर्म यदि भवताम् इच्छा वर्तते ग्रामः कर्म अस्ति वाक्ये तदा ग्रामस्य अपादान संज्ञा, यदि विद्यालयः कर्म वर्तते तदा विद्यालयस्य अपादान संज्ञा। यथा भवद्भिः इष्टं वर्तते तद्वत् वाक्य प्रयोगः भवतु। यदि विद्यालयात् ग्रामं गच्छति तर्हि यथा विभागजनक क्रियानाश्रयत्वं विद्यालये वर्तते तद्वत् कर्मणि अपि अस्ति। एवञ्च ग्रामस्यापि अपादान संज्ञा स्यात्। तद्दोषवारणाय अत्र विभागाश्रयत्वम् इत्यपि विशेषणं दातव्यम्। एवञ्च इदानीं विश्लेष हेतु क्रियानाश्रयत्वे सति विभागाश्रयत्वम् अत्र ग्रामे विभागाश्रयत्वम् इत्यस्य अर्थः यद्यपि विभागः वर्तते, विभागाश्रयत्वम् अस्ति, देवदत्तः विद्यालयात् ग्रामं गच्छति इत्यादि स्थले यत्किंचित् विभागाश्रयत्वं वर्तते, किंतु गमधात्वर्थ उत्तरदेश संयोगानुकूल व्यापार जन्य विभागा, व्यापार जन्य यह विभागः तदाश्रयत्वं ग्रामे नास्ति। न अवगतम्? विभागाश्रयत्वं ग्रामे अस्ति न वा? यत्किंचित् विभागस्य आश्रयः ग्रामः अस्ति न वा? अस्ति। तस्मात् सामान्यतया विभागाश्रयत्वाभावः ग्रामे न वर्तते, अपितु प्रकृत धातुपात व्यापारजन्य विभागाश्रयत्वाभावः ग्रामे अस्ति। ग्रामे यह कश्चन विभागः भवतु, किंतु गमधात्वर्थ व्यापारजन्यः यह विभागः सह विभागः विद्यालये वर्तते, देवदत्ते वर्तते, ग्रामे नास्ति। एवं खलु? तर्हि प्रकृत धातुपात व्यापारजन्य विभागाश्रयत्वं, विभागाश्रयत्वम् इत्युक्ते प्रकृत धातुपात व्यापारजन्य विभागाश्रयत्वं ग्रामे नास्ति इति कृत्वा कर्मणः ग्रामस्य अपादान संज्ञा न भवति। तर्हि अत्र अपादान लक्षणे यदि विशेषणं न दीयते तथा सति कर्तरि अतिव्याप्तिः, यदि विशेष्यांशः न दीयते चेत् कर्मणि अतिव्याप्तिः स्यात्। अतः कर्तृकर्मणोः अतिव्याप्तिवारणाय विशेष्य विशेषण दलयोः लक्षणे सार्थक्यं वर्तते। तदनन्तरं वाक्यपदीये अपाये यद उदासीनं चलं वा यदि वाचलं ध्रुवमेव तदावेशात् तदापादानमुच्यते। अग्रे
किम किम पततो ध्रुव एवासो यस्माद् अस्वात् पतत्यसौ तस्यापि अश्वस्य पतने कुड्यादि ध्रुवमुच्यते। अत्र अचलमपि ध्रुवं विवक्षितम् एवञ्च चलमपि ध्रुवं विवक्षितम्। यथा कुड्यात् पतति, अत्र कुड्यम् इत्युक्ते स्थिरं ध्रुवं पर्वतः, पर्वतात् पतति, अत्र विभागस्य अवधिः यः वर्तते। विभागस्य अवधि इत्युक्ते विभागः उत्पन्नः खलु, तर्हि विभागस्य टर्निंग पॉइंट, स्टार्टिंग पॉइंट, विभागस्य स्टार्टिंग पॉइंट यस्मात् विभागः जातः, तर्हि विभागस्य अवधिभूतं किमस्ति? अचलं पर्वतः वर्तते, ध्रुवम् अचलं पर्वतः वर्तते, तस्य यथा अपादान संज्ञा भवति तद्वत् धावतः अश्वात् पतति इति चलस्य अश्वस्यापि अपादान संज्ञा भवति। कुतः इति चेत् यथा अचलं ध्रुवं विभागजनक क्रियानाश्रयः वर्तते तदवत् धावन क्रिया विशिष्टः अश्वः अपि विभागजनक क्रियानाश्रयः वर्तते। तस्मात् अश्वस्यापि धावन क्रिया विशिष्ट अश्वस्यापि विभागजनक क्रियानाश्रयत्वात् विभागाश्रयत्वाच्च अपादान संज्ञा भवति। अतः अश्वात् पतति, कुड्यात् पतति, धावतः अश्वात् पतति इत्यादि स्थले स्थिरस्य अचलस्य ध्रुवस्य अपादान संज्ञा भवति, तदवत् चलस्यापि ध्रुवस्य अपादान संज्ञा भवति। इतः परं यदि एवं अपादान लक्षणम उच्यते विश्लेष हेतु क्रियानाश्रयत्वे सति विभागाश्रयत्वं चेत् परस्परान् मेषौ अपसरतः अत्र अपादान संज्ञा न स्यात्, यतोहि तत्र एक एव विभागः वर्तते। परस्परान् मेषौ अपसरतः, मेष शब्दस्य अर्थः ज्ञायते न? भेड़, भेड़, मंगल भाषायां भेड़ा, भेड़ा उच्यते। तर्हि भेड़ा का लड़ाई देखे हो? हाँ, किम किम, हाँ हाँ हाँ, उसका लड़ाई देखे हो? डिस्कवरी में देखे हो? वो कैसे लड़ता है? दोनों अलग अलग पहले खड़ा रहते हैं, ऐसे करके ऐसे फट दे टकराता, टकराने के बाद में वो दोनों फिर से एक साथ पीछे हटते हैं, ऐसे ऐसे हट करके फिर दोनों मूड बनाएगा, उसके बाद में खटाट ऐसे लड़ेगा, फिर जो है दोनों पीछे हटता है। तदानीम परस्परात् मेषौ अपसरतः इति वाक्य प्रयोगः भवति। इदानीम अपसरण क्रियाजन्य यह विभागः सः विभागः एक एव अस्ति, एवं खलु? तर्हि यदि अपसरण क्रिया तु अस्मिन्नपि मेषे वर्तते, अस्मिन्नपि मेषे वर्तते। मेषे इत्युक्ते एवं यदि युद्धं करोति एवं भवान् पश्यति तर्हि भवतां दक्षिण भागे यः मेषः वर्तते तत्रापि अपसरण क्रिया अस्ति न वा? वाम भागे यः मेषः वर्तते तस्मिन्नपि मेषे अपसरण क्रिया वर्तते न वा? अस्ति नास्ति? अस्ति। एवञ्च विभागाश्रयत्वं तु उभयोः मेषयोः वर्तते, किन्तु विभागजनक क्रियाश्रयत्वमेव अस्ति, क्रियानाश्रयत्वं न वर्तते। विभागजनक क्रिया अपसरण क्रिया, अपसरण क्रियाश्रयत्वमेव
मेषे अस्ति न मेषयोः वर्तते न तु विभाग जनक अपसरण क्रियानाश्रयत्वं मेषयोः वर्तते। तथा च इदानीं मेषयोः अपादान संज्ञा न स्यात्। अपादान संज्ञायाः अभावे उभय मेषवाचकात् परस्पर शब्दात् पंचमी न स्यात्। तथा च परस्परान् मेषौ अपसरतः इति वाक्य प्रयोगः न स्यात्। एतदर्थम् अग्रिम कारिका आगता मेषयोः स्वक्रियापेक्षं कर्तृत्वञ्च पृथक् पृथक् मेषान्तर क्रियापेक्षम् अवधित्वञ्च पृथक् पृथक् नास्ति अत्र। हाँ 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 एवं अर्थात विवक्षा कीदृशी अस्ति चेत् मेषयोः स्वक्रियापेक्षं कर्तृत्वञ्च पृथक् पृथक् मेषान्तर क्रियापेक्षम् अवधित्वञ्च पृथक् पृथक्। अर्थात उभय कर्मज विभाग स्थले कारिकायाः पूर्वार्धस्य अर्थः उभय कर्मज विभाग स्थले इदानीम् उभयोः मेषयोः अपसरण क्रियारूप कर्म वर्तते। तेन अपसरण क्रियारूप कर्मणा विभागः जायते। एक एव विभागः अस्ति। तादृश विभागाश्रयत्वम् उभयोः मेषयोः वर्तते। तर्हि उभय कर्मज विभाग स्थले विभागस्य विभागाश्रयत्वस्य उभयस्मिन् मेषे सत्वेपि विभागजनक क्रिया आश्रयत्वस्य उभयस्मिन् मेषे क्रियानाश्रयत्वस्य उभयस्मिन् मेषे अभावात् उभयोः मेषयोः ध्रुवत्वं न स्यात् इति प्रश्नः। तस्य समाधानं मेषयोः स्वक्रियापेक्षम्। इदानीं वामभागे यः मेषः वर्तते सः मेषः स्वक्रियापेक्षया कर्ता भवति। दक्षिणभागे यः मेषः वर्तते सः मेषः स्वक्रियापेक्षया कर्ता भवति। तर्हि मेषयोः स्वक्रियापेक्षं कर्तृत्वञ्च पृथक् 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 कर्तृत्वं वर्तते। पृथक् पृथक् कर्तृत्वं किमर्थमस्ति? यतोहि कारणभेदेन कार्यभेदः भिद्यते खलु। तर्हि क्रियायाः कारणं किमस्ति? कर्ता। क्रियायाः कारणं किं वर्तते? क्रियायाः कारणं भवति कारकम्। क्रियाजनकं कारकं खलु। क्रियाजनकत्वं कारकत्वं। तर्हि क्रियायाः कारणं भवति कारकम्। यदि कारक भेदः वर्तते चेत् नूनं क्रियाभेदः भवत्येव। एवं खलु। अत्र परस्परान् मेषौ अपसरतः अपसरण क्रिया या वर्तते तस्याः अपसरण क्रियायाः जनकं कारकं भिन्नं भिन्नम् अस्ति। एकमेव वा कारकं वर्तते? भिन्नं भिन्नम्। अयं मेषः भिन्नः अयं मेषः भिन्नः। किमर्थं मेषयोः भेदः वर्तते? यतोहि यः अयं मेषः वर्तते अपसरण क्रियायाः जनकीभूतः मेषः सः मेषः अपि कार्यभूतः। तस्य कारणं भिन्नम् अस्ति। एवं खलु। अस्य मेषस्य कारणं भिन्नं वर्तते। अस्ति न वा? तस्मात् कारणभेदात् अत्र भेदः अत्र भेदात् अपसरण क्रियायां भेदः। एवं खलु। तर्हि मेषयोः स्वक्रियापेक्षं कर्तृत्वञ्च पृथक् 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 कर्तृत्वं वर्तते। मेषान्तर क्रियापेक्षम् अयं यः मेषः वर्तते। इदानीं मेषः यदि भिन्नः कारणं भिन्नं तर्हि तन्निष्ठः यः अपसरणानुकूल व्यापारः सोऽपि भिन्नः वर्तते खलु। तर्हि तस्य अनाश्रयः कः मेषः भवति? वामभागस्थः मेषः। तर्हि मेषान्तर क्रियापेक्षम् इत्युक्ते अयं मेषान्तरं वर्तते। तर्हि मेषान्तरनिष्ठः यः
विभागजनक अपसरणानुकूल व्यापारः तस्य अनाश्रयः अन्यः मेषः भवति न वा? अन्यः मेषः मेषान्तरं, तर्हि अन्यः मेषः भवति न वा? एतन्मेषनिष्ठ विभागजनक अपसरण क्रियानाश्रयत्वम् अस्मिन् मेषे भवति न वा? भवति। तस्मात् तत्र विभागाश्रयत्वं विभागस्य ऐक्येपि विभागजनक क्रियायाः भेदात् एकमेषनिष्ठ विभागजनक क्रियानाश्रयत्वस्य अपरस्मिन् मेषे अपरमेषनिष्ठ विभागजनक क्रिया अनाश्रयत्वस्य अस्मिन् मेषे सत्वेन उभयोः मेषयोः अपादान संज्ञा भवति। अतएव मेषान्तर उभय कर्मज विभाग स्थले मेषान्तर क्रियापेक्षं कर्तृत्वञ्च पृथक् पृथक् अतएव उभौ परस्परात् उभौ मेषौ अपसरतः कर्तृत्वमपि अस्ति अपादानत्वमपि वर्तते। तर्हि मेषान्तर क्रिया नहीं मेषयोः स्वक्रियापेक्षं कर्तृत्वञ्च पृथक् पृथक् मेषान्तर क्रियापेक्षं अवधित्वञ्च पृथक् पृथक् अतः परस्परात् मेषौ उभौ अपसरतः इति वाक्य प्रयोगः भवति इति कारिकायाः संक्षिप्तः अर्थः। अत्र दलसार्थक्य विचारः स्वयं भूषण ग्रन्थे भूषणकृता करिष्यते तस्मात् नोच्यते। कारिकायाः अर्थः अवगतः खलु? तदनन्तरम् अग्रे पठन्तु। अस्यार्थः अपाये विश्लेष हेतु क्रियायां सामान्यतया कारिकायाः अर्थः ज्ञातः। इदानीं तत्र यत्किञ्चित् दलसार्थक्य विचारः वर्तते स विचारः ग्रन्थकृद्भिः स्वयमेव क्रियते। अपाये विश्लेष हेतु क्रियायां अपाय शब्दस्य अर्थः विश्लेष हेतु क्रिया। तर्हि अपाये इत्यस्य अर्थः विश्लेष हेतु क्रियायाम् उदासीनम् अनाश्रयः। उदासीन पदार्थः कः भवति? क्रियानाश्रयः उदासीनम्। तर्हि क्रियानाश्रय इत्यनेन सूत्रस्थ ध्रुव पदार्थम् आचष्टे। कारिकाय उदासीन इति पदेन ध्रुव पदार्थः उच्यते। तर्हि अपाये यद उदासीनं ध्रुवं कीदृशं तद् ध्रुवम् अत्र विवक्षितं? चलम् अचलं वा ध्रुवं तस्य ध्रुवम् इत्युक्ते अवधिभूतं तस्य ध्रुवस्य अपादान संज्ञा भवति। एवं खलु? पठन्तु। उदासीनम् अनाश्रयः अतदावेशात् तत्क्रिया। इदानीम् अतदावेशात् अपाये यद उदासीनं चलं वा यदि वा चलं ध्रुवम् अतदावेशात् सर्वत्र प्रथमा आसीत् अतदावेशात् इत्यत्र पंचमी कृता। तर्हि इयं पंचमी हेतौ वर्तते। तर्हि कस्य हेतुत्वम् अनया पंचम्या बोध्यते? तर्हि चलस्य ध्रुवत्व हेतुत्वं बोध्यते। चलं कथं ध्रुवं भवति? यतोहि चलं ध्रुवम् इति परस्पर व्याघातः वर्तते। ध्रुवम् इत्यस्य लोके तु अर्थः भवति स्थिरं। तर्हि अत्र स्थिरं चलम् इति कथनेन परस्पर व्याघातः वर्तते। वदतो व्याघातः अस्ति। यत् ध्रुवं वर्तते तत् कथं चलं स्यात्? ध्रुवम् इत्युक्ते स्थिरं। स्थिरं कथं चलं भवेत्? एवं खलु? तर्हि उच्यते भवितुमर्हति। कुतः? अतदावेशात् चलं ध्रुवं भवितुमर्हति अतदावेशात्। अतदावेशात् इत्युक्ते विश्लेष हेतु क्रियानाश्रयत्वात्। लोकेऽपि क्रियानाश्रयस्य स्थिरस्य कृते ध्रुव इति शब्दस्य प्रयोगः भवति खलु? अत्रापि क्रियानाश्रय एव वर्तते किन्तु विश्लेष हेतु क्रियानाश्रयः। अत्र क्रियायां विश्लेष हेतुत्व विशेषणं किमर्थं दातव्यम् इति तस्य सार्थक्यम् अग्रे स्वयमेव प्रतिपादितं वर्तते। अतः अनुपदमेव वक्ष्यन्ति ग्रन्थकाराः।
एवं च विश्लेष हेतु क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम् इति फलितम्। हाँ, एवंच विश्लेष हेतु क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम् अपादानत्वम् इति फलितम्। इदानीं दलसार्थक्य विचारः। वृक्षात् पर्णं पतति इत्यत्र कर्तरि अतिव्याप्तिवारणाय विश्लेष हेतु क्रियानाश्रयत्वम् इति विशेषणं लक्षणे दत्तं वर्तते। कर्मणि अतिव्याप्तिवारणाय विभागाश्रय एवं विश्लेषाश्रयत्वं विभागाश्रयत्वम् इति विशेषणं दत्तं वर्तते। अत्र भवतां प्रश्नः स्यात्, यदि विशेषणं नोपादीयते तथा सति कुत्र अतिव्याप्तिः? वृक्षात् पर्णं पतति, अत्र पर्णस्यापि अपादान संज्ञा स्यात् इति कृत्वा अतिव्याप्तिः। एवं खलु अस्याः अतिव्याप्तेः वारणाय केवलं क्रियानाश्रयत्वम् इत्येव उच्यताम्। क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम् अपादानत्वम् तावतापि पर्णस्य अपादान संज्ञा वारयितुं शक्यते, यतोहि पर्णं क्रिया आश्रय एव वर्तते, क्रियायाः अनाश्रयः नास्ति। पतधात्वर्थ क्रियाश्रयत्वं कुत्र अस्ति? पर्णे वर्तते। अतः पर्णस्य अपादान संज्ञायाः वारणं तु क्रियानाश्रयत्व विशेषण दानेनैव भवति। तत्र क्रियायां विश्लेष हेतुत्वं विशेषणं किमर्थं प्रदत्तं वर्तते? सामान्यतया क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वम् अपादानत्वं कर्तरि सर्वत्र अतिव्याप्तिः वारयितुं शक्यते खलु? शक्यते न वा? तर्हि अत्र किमर्थं क्रियायां विश्लेष हेतुत्व विशेषणं दत्तं? सामान्यतया क्रियानाश्रयत्वं न विवक्षते, अपितु विश्लेष हेतु क्रियानाश्रयत्वम् इति विवक्षा वर्तते। तर्हि एतादृश्याः विवक्षायाः किं कारणं? तर्हि उच्यते अव्याप्तिस्य। कुतः? कुत्र अतिव्याप्तिः? धावतो अश्वात् पतति, अत्र अश्वस्य अपादान संज्ञा अपेक्षिता वर्तते। यदि सामान्यतया क्रियानाश्रयत्वम् इति उच्यते तदा अश्वस्य अपादान संज्ञा न स्यात्, यतोहि देवदत्तः धावतो अश्वात् पतति, अत्र अश्वस्य अपादान संज्ञा अपेक्षिता वर्तते, किंतु अश्वः धावन क्रियायाः आश्रय एव वर्तते, अनाश्रयः नास्ति। तर्हि क्रियानाश्रयत्वे सति विभागाश्रयत्वम् अपादानत्वं यदि उच्येत तथा सति देवदत्तः धावतः अश्वात् पतति, अत्र अश्वस्य अपादान संज्ञा न स्यात्। अपादान संज्ञायाः अभावे पंचमी न स्यात्। एवंच तत्सामानाधिकरण्यात् विशेषणवाचकात् धावत् शब्दात् अपि पंचमी न स्यात्। तथा च देवदत्तः अश्वात् धावतः अश्वात् पतति इति प्रयोगस्य विलयापत्तिः। अतः अश्वस्य अपादान संज्ञा सिद्ध्यर्थम अर्थात अव्याप्ति दोष वारणार्थम क्रियायां विश्लेष हेतुत्व विशेषणं दातव्यम्। अश्वे क्रियाश्रयत्वं तु वर्तते, किंतु धावन क्रिया विभाग जनिका क्रिया न वर्तते। विभाग जनिका क्रिया इत्युक्ते अत्र देवदत्तः धावतः अश्वात् पतति इत्यत्र वाक्ये प्रयुक्तः प्रधानीभूतः व्यापारः वर्तते पत धात्वर्थ व्यापारः। तादृश व्यापार जन्यः यः विभागः वर्तते तं विभागं प्रति पतधात्वर्थ व्यापारस्यैव हेतुत्वं वर्तते, धावुधात्वर्थ व्यापारस्य न। यद्यपि धावुधात्वर्थ व्यापारः अपि विभागजनकः वर्तते एव, किन्तु अत्र यः विभागः विवक्षितः तस्य विभागस्य सः व्यापारः जनकः नास्ति। तस्य विभागस्य जनकः पतधात्वर्थः व्यापार एव वर्तते। न अवगतम्? एवंच विश्लेष हेतु क्रिया पदेन अत्र तद् विश्लेष हेतु क्रिया इति विवक्षितं वर्तते।
विश्लेष हेतु क्रिया न यतो ही धावन क्रियापि विश्लेष हेतु क्रिया एव वर्तते। यस्य कस्यचित् विश्लेषस्य विभागस्य जनिका क्रिया तो धावन क्रिया अस्ति एव, किंतु अत्र यह विभागः विवक्षितः तस्य विभागस्य जनकः धावु धात्वर्थः व्यापारः न वर्तते इति कृत्वा विश्लेष हेतु इत्यस्य अर्थः तद् विश्लेष हेतु क्रियानाश्रयत्वे सति तद् विभागाश्रयत्वं तत् क्रियायाम् अपादानत्वम् इति अपादान लक्षणं वक्तव्यम्। एवञ्च तत्पदेन तत् विश्लेष पदेन अत्र वाक्ये यः विश्लेषः विवक्षितः स विश्लेषः ग्राह्यः, तर्हि तत् विश्लेष इत्यनेन पतधात्वर्थ व्यापारजन्य विश्लेषः विवक्षितः, तज्जनक क्रिया पतधात्वर्थ व्यापारात्मिका क्रिया तद अनाश्रयत्वम् अश्वे वर्तते। एवं खलु एवञ्च विभागाश्रय तद् विभागाश्रयत्वमपि अश्वे अस्ति, अतः अश्वस्य अपादान संज्ञा भवति, इदानीम् अव्याप्तिः न वर्तते। एवञ्च अश्वे अपादान संज्ञायाः अव्याप्ति वारणाय क्रियायां विश्लेष हेतुत्व विशेषणम् इति क्रियायां विश्लेष हेतुत्व विशेषणं दातव्यम्। विश्लेष हेतुत्वम् इत्यस्य तद् विश्लेष हेतुत्वम् इत्यर्थः। एवञ्च इदानीम् अपादान लक्षणं किं पर्यवसन्नम्? तद् विश्लेष हेतु क्रियानाश्रयत्वे सति तद् विश्लेषाश्रयत्वं तत् क्रियायाम् अपादानत्वम्। एवं खलु? पठन्तु। धावतोष्पात् पतति इत्यत्र अश्वस्य क्रियाश्रयत्वात् विश्लेष हेतु इति। कुड्यात् पततः अश्वात् पतति इत्यत्र अश्वस्य विश्लेषजनक क्रियाश्रयत्वेपि तत् न विरुद्धम् इत्याह यस्माद् अश्वात् इति। हाँ, इदानीं कुड्यात् पततः अश्वात् पतति, कुड्यात् पततः अश्वात् पतति। अत्र यदि तद्विश्लेष हेतु क्रियानाश्रयत्वे सति तद्विश्लेष हेतु क्रियाश्रयत्वं तत्क्रियायाम् अपादानत्वम् इति उच्यते चेत् अत्र अश्वस्यापि कुड्यात् पततः अश्वस्यापि अपादान संज्ञा भवति। यतोहि कुड्यात् अश्वः पतति, कुड्यात् अश्वः पतति, तर्हि अत्र अश्वनिष्ठा या पतधात्वर्थ अश्वनिष्ठाया पतधात्वर्थ व्यापारात्मिका क्रिया वर्तते, तया क्रियया जन्यः यः विभागः तस्य आश्रयः कुड्यं वर्तते। एवं खलु? तर्हि तत्पदेन अत्र कुड्यनिष्ठ विभागजनक व्यापारः ग्राह्यः। तर्हि कुड्यनिष्ठ विभागजनक व्यापारानाश्रयत्वम् अस्ति न वा कुड्ये? अस्ति। एवञ्च तद्विभागाश्रयत्वमपि कुड्ये वर्तते। कुड्यनिष्ठ विभागजनक क्रियाश्रयत्वम् अस्ति अश्वे, अनाश्रयत्वं वर्तते कुड्ये, विभागाश्रयत्वमपि अस्ति कुड्ये। अतः यदा अश्वनिष्ठ पतन क्रिया वर्तते तत्क्रियां प्रति अपादानत्वं भवति कुड्यम्। देवदत्तः कुड्यात् पततः अश्वात् पतति, तर्हि देवदत्त निष्ठा या क्रिया तस्यां क्रियायाम् अपादानं भवति अश्वः, न तु कुड्यम्। कुड्यम् अश्व निष्ठ क्रियां प्रति एव अपादानत्वं वर्तते, देवदत्त निष्ठ पतन क्रियां प्रति कुड्यम् अपादानं न वर्तते, अपितु अश्व एव वर्तते। एवं खलु? एवञ्च इदानीम् अत्र तद्विभाग पदेन अश्वनिष्ठः विभागः ग्राह्यः। तर्हि अश्वनिष्ठ विभागजनक विश्लेष अश्वनिष्ठ विभागजनक क्रियानाश्रयत्वम् अश्वे क्रिया किन्निष्ठा क्रिया? देवदत्त निष्ठ क्रिया खलु? अश्वनिष्ठा यः विभागः
तस्य विभागस्य जनिकीभूता क्रिया किन्निष्ठा वर्तते? नावगतम्। न इद अस्वनिष्ठा यह विभागः, तस्य विभागस्य जनिकीभूता क्रिया का देवदत्तनिष्ठ क्रिया एव अस्ति। वाक्य प्रयोगः कथम् अस्ति? कुड्यात् अश्वः पतति, एवं खलु? तर्हि कुड्यात् अश्वः पतति, अत्र कुड्यनिष्ठा यः विभागः, तस्य विभागस्य जनकीभूता क्रिया अश्वनिष्ठा वर्तते, एवं खलु? कुड्यात् पततः अश्वात् देवदत्तः पतति, तर्हि अत्र विभागः द्विष्ठः, देवदत्तनिष्ठः अथ च अश्वनिष्ठः। तर्हि अश्वनिष्ठः यः विभागः, तस्य विभागस्य जनकीभूता क्रिया किन्निष्ठा? देवदत्तनिष्ठैव। एवञ्च इदानीम् अश्वनिष्ठ विभागजनक क्रियानाश्रयत्वम् अश्वे अस्ति न वा? अस्ति। एवञ्च विभागाश्रयत्वमपि वर्तते। अतः उभयोः, कुड्यस्यापि अथ च अश्वस्यापि अपादान संज्ञा भवति। तस्मात् अपादान लक्षणे इदानीं तच्छब्दस्य प्रवेशः कार्यः। तद् विभागजनक क्रियानाश्रयत्वे सति तद् विभागाश्रयत्वं तत्क्रियायाम् अपादानत्वं। यदा धावन क्रियायां पतन क्रियायाम् अश्वकर्तृक पतन क्रियायाम् अपादानत्वम् उच्यते, तदा कुड्यस्य अपादानत्वं भवति। यदा देवदत्त कर्तृक पतन क्रियायाम् अपादानत्वम् उच्यते, तदा कुड्यस्य न अपादानत्वम् अपितु अश्वस्य अपादानत्वम्। तर्हि तद्विभाग जनक क्रियानाश्रयत्वे सति तद्विभागाश्रयत्वं तत्क्रियायाम् अपादानत्वम् इति लक्षणं पर्यवसन्नम्। अवगतम्? हाँ। कुड्यात् पततः अश्वात् पतति इत्यत्र अश्वस्य विश्लेषजनक क्रियाश्रयत्वेपि तत् न विरुद्धम् इत्याह यस्माद् अश्वात् इति। तद् विश्लेष हेतु क्रियानाश्रयत्वे सति इति विशेषणीयम् इति भावः। हाँ। एवं अश्वनिष्ठ क्रियानाश्रयत्वात् कुड्यादेः अपि ध्रुवत्वम् इत्याह। अश्वनिष्ठ विभाग जनक क्रियानाश्रयत्वात् कुड्यादेः अपि ध्रुवत्वम्, एवं खलु? एवञ्च देवदत्तनिष्ठ विभाग जनक क्रियानाश्रयत्वात् अश्वस्यापि ध्रुवत्वम्। अवगतम्? उभय कर्मज विभाग स्थले विभागस्य ऐक्यात् तद् उभय कर्मज विभाग स्थले परस्परान् मेषौ उभौ अपसरतः। अत्र उभय मेष कर्मज विभागः, विभागः संयोग जन्यः अर्थात केवलं विभागः, विभागज विभागः एवञ्च उभय क्रियाजन्यः विभागः इति विभागस्य त्रैविध्यं वर्तते। विभागः अन्यतर क्रियाजन्य विभागः। पर्वतात् देवदत्तः पतति, देवदत्ते एव क्रिया वर्तते, पर्वते क्रिया नास्ति, एवं खलु? तर्हि अन्यतर क्रियाजन्य विभागः एकः, उभय क्रियाजन्य विभागः परस्परान् मेषौ अपसरतः। उभयोः मेषयोः क्रिया वर्तते, ताभ्यां क्रियाभ्यां विभागः जायते इति उभय कर्मज विभागः। एवञ्च विभागज विभागः, विभागजन्य विभागः। यथा संयोगज संयोगः भवति तद्वत् विभागज विभागः, विभागजन्योपि विभागः। अत्र पश्यन्तु, विभागः उत्पन्नः न वा? तर्हि हस्त वस्त्र विभाग जन्यः विभागः काय वस्त्र विभागः। तर्हि यथा संयोगज संयोगः भवति तद्वत् विभागज विभागोऽपि। अत्र तु उभय कर्मज विभागः वर्तते। उभय कर्मज विभाग स्थले अयं विभागः एकः। एवञ्च विभागाश्रयत्वं तु उभयस्मिन् मेषे वर्तते,
किंतु विभाग जनक क्रियानाश्रयत्वम् उभयस्मिन् में से नास्ति चेत परस्परान्मेषौ अपसरतः इति वाक्यस्य साधुत्वं न स्यात्। परस्पर पदार्थस्य मेषस्य उभय मेषस्य अपादान संज्ञा न स्यात् इति आपत्तिः। उभय कर्मज विभाग स्थले विभागस्य ऐक्यात् तद्विश्लेषजनक क्रियानाश्रयत्वाभावात् परस्परस्मान् मेषौ अपसरतः इति न स्यात् इति आशंक्य समाधत्ते उभावपि इति। इति आशंक्य समाधत्ते कारिकायाम् उभय कर्मज विभाग स्थले परस्पर कारिकायाः व्याख्यानं तु जातं खलु। मेषयोः स्वक्रियापेक्षं समाधानं वर्तते। मेषयोः स्वक्रियापेक्षं कर्तृत्वञ्च पृथक् पृथक् मेषान्तर क्रियापेक्षम् अवधित्वञ्च पृथक् पृथक् इति समाधानं जातम् आसीत्। कारिकायाः संक्षिप्तः अर्थः अपि भवद्भिः अवगतः। इदानीं कोण्डभट्टैः व्याख्यानं क्रियते। मेषान्तरेति यथा निश्चल मेषात् अपसरत् दृष्टान्तः ददाति। एकः क्रियारहितः मेषः वर्तते, निश्चल मेषः। तस्मात् निश्चल मेषात् यदि क्रियाविशिष्टः मेषः अपसरति तदा निश्चलात् मेषात् मेषः अपसरति इति प्रयोगः भवति खलु। कुतः अयं प्रयोगः? यतोहि विभागाश्रयत्वं तु सचल मेषे वर्तते एव। एवञ्च विभागजनक क्रियानाश्रयत्वं तस्मिन् निश्चले मेषे विभागाश्रयत्वं सचल मेषे निश्चल मेषे च विभागस्य दुष्टत्वात् विभागाश्रयत्वं उभयत्रापि अस्ति, किन्तु विभागजनक क्रियानाश्रयत्वं निश्चल मेषे वर्तते। अतः यथा तत्र निश्चल मेषस्य अपादानत्वं भवति तदवत् सचल मेषस्थलेपि अपादान संज्ञा भविष्यति। कुतः इति चेत् अत्र अपसरण क्रियां प्रति उभयोः मेषयोः कर्तृत्वं भिन्नं भिन्नं वर्तते। कर्तृत्वं भिन्नं भिन्नम् अस्ति चेत् कारणभेदात् कार्यभेदः। अपसरण क्रियां प्रति कर्तुः कारणत्वं वर्तते, कारकत्वात् क्रियाजनकस्यैव कारकत्व नियमात्। एवञ्च इदानीं क्रियाजनकं यत् कारकं वर्तते तत्कारकं भिन्नं भिन्नम्। अतः उभयोः मेषयोः या अपसरण क्रिया वर्तते सापि भिन्ना भिन्ना। तथा च एतद्मेषनिष्ठ विभागजनक अपसरण क्रियानाश्रयत्वम् अस्मिन् मेषे वर्तते, एतद्मेषनिष्ठ विभागजनक क्रियानाश्रयत्वम् अस्मिन् मेषे वर्तते इति कृत्वा विभागाश्रयत्वस्य उभयस्मिन् मेषे एवञ्च विभागजनक क्रियानाश्रयत्वस्य च उभयस्मिन् मेषे सत्वेन उभयोः मेषयोः अपादान संज्ञा भवति। यथा निश्चलमेषात् अपसर द्वितीय मेषस्थले निश्चलमेषस्य अपसरण मेषक्रियाम् आदाय ध्रुवत्वं तथा अत्रापि विभागैक्येपि क्रियाभेदात् एकक्रियाम् आदाय क्रियाभेदः कुतः वर्तते? कारकभेदात्। एवं खलु क्रियाभेदः जातः तर्हि एतत् कारकनिष्ठ क्रियानाश्रयत्वम् अस्मिन् कर्तृकारके एतत् कारकनिष्ठ क्रियानाश्रयत्वम् अस्मिन् कारके वर्तते। क्रियाभेदात् एकक्रियाम् आदाय परस्य ध्रुवत्वम् इति। तथा च विश्लेषाश्रयत्वे सति तज्जनक तत्क्रियानाश्रयत्वं तत्क्रियायाम् अपादानत्वं वाच्यम्। तद्विश्लेष हेतु क्रियानाश्रयत्वे सति तद्विश्लेषाश्रयत्वं तत्क्रियायाम् अपादानत्वम् इति लक्षणम् अत्र गच्छति। तस्मात् उभयोः मेषयोः अपादान संज्ञा भविष्यति। क्रिया च अत्र धात्वर्थः न तु स्पन्दः। अत्र लक्षणे विश्लेष हेतु क्रियानाश्रय तद्विश्लेष हेतु क्रियानाश्रयत्वे सति तद्विश्लेषाश्रयत्वं तत्क्रियायाम् अपादानत्वम् इति लक्षणं कृतं खलु।
एवं एवं किञ्चित् न्यूनं भवति चेत् सम्यक्। अस्तु, अत्र क्रियाशब्देन कस्य ग्रहणं? क्रिया इत्युक्ते यदि व्यापारः तर्हि स्पन्दोऽपि व्यापारः भवति, एवं खलु? स्पन्दः अपि व्यापारः भवति। स्पन्दः इत्युक्ते ज्ञायते? स्पदी किञ्चित् चलने, स्पदी किञ्चित् चलने, यदा शरीरे किञ्चित् कम्पनं भवति तदा स्पन्दते इति प्रयोगः। स्पदी किञ्चित् चलने, यदि स्वल्पः व्यापारः जायते, कदाचित् उत्सवे कश्चन भवति सम्पूर्णतया तु नृत्यं न करोति, किन्तु एवं एवं किञ्चित् स्पन्दनं किञ्चित् जायते खलु, न दृष्टवान् अस्ति, सम्यक्तया न करोति हस्तपादौ प्रसार्य नृत्यं न करोति, किन्तु किं किं किम् उच्यते? एवमेव न तथा भवति, प्रायः वृद्धाः तथा कुर्वन्ति। अभ्यन्तरे इच्छा तु भवति किन्तु सामर्थ्याभावात् तथा कर्तुं न शक्यते, किन्तु स्वल्पम् एवं एवं भवति, तदा तत् स्पन्दनम् इति उच्यते। स्पदी स्पदी किञ्चित् चलने इति अस्माकं यदा स्वामीचरणैः साकम् अहं काशी हिन्दू विश्वविद्यालये पठन् आसम्, तदा तत्र स्पन्दन प्रतियोगिता विश्वविद्यालये भवति स्म। स्पन्दन प्रतियोगिता काशी हिन्दू विश्वविद्यालयेन आयोज्यमाना या प्रतियोगिता वर्तते, तस्याः प्रतियोगितायाः नाम स्पन्दनम् अस्ति। स्पन्दन प्रतियोगिता। तदा एके विद्वांसः तदानीं विभागे आगच्छन्तः आसन्, जयशङ्करलाल त्रिपाठी गुरुचरणः। तैरेव एवं व्याख्यानं कृतं यत् स्पदि किञ्चित् चलने, स्पन्दनम् इत्युक्ते किञ्चित् चलने, तर्हि हिंदी भाषायां थिरकना, थिरकना इति भवति। सम्यक्तया नृत्यं न करोति, किन्तु एवं अतः सोऽपि व्यापारः वर्तते खलु। तर्हि अत्र अपादानलक्षणे प्रविष्टा या क्रिया सा धात्वर्थ क्रिया एव विवक्षिता वर्तते, स्पन्दः न विवक्षितः वर्तते, एवं खलु। तेन वृक्षे यदि स्पन्दः जातः, वृक्षे यदि स्पन्दः जातः, स्पन्दः इत्युक्ते यदा वेगेन वायु प्रचलति तदा वृक्षे स्पन्दः भवति। तर्हि तादृशस्थले वृक्षात् वस्त्रं पतति इति प्रयोगः इष्यते। यदि स्पन्दः जातः, स्पन्दकारणात् वृक्षे आश्रितं वस्त्रं यदि भूमौ पतति तदा वृक्षात् वस्त्रं पतति इति प्रयोगः भवति। अत्र यदि स्पन्दः धात्वर्थ क्रिया शब्देन धात्वर्थ क्रिया यदि न विवक्षिता स्यात्, तर्हि स्पन्दाश्रयत्वं, विभागजनक स्पन्दाश्रयत्वं वृक्षे अस्ति न वा? अयं विभागः यथा पतधात्वर्थ व्यापारजन्यः वर्तते, तदवत् स्पन्दजन्यः विभागः अस्ति न वा? इदानीं वृक्षाश्रितस्य वस्त्रस्य पतनं कुतः जातं? यदा वृक्षे स्पन्दः जातः, अतएव अयं वृक्षः वर्तते, अत्र वायुः वेगेन प्रचलति, तर्हि वृक्षशाखा एवं एवं करोति, तर्हि वस्त्रं नीचैः अपतत्। तदानीं कः प्रयोगः इष्यते? वृक्षात् वस्त्रं पतति। तर्हि अत्र यदि क्रियापदेन धात्वर्थ क्रिया न उच्येत, सामान्यतया क्रिया स्पन्दः अपि गृह्येत, तथा सति
विभाग जनक स्पंदाश्रयत्वं वृक्षे वर्तते इति कृत्वा वृक्षस्य अपादान संज्ञा न स्यात्। एवं खलु। तथा सति वृक्षात् वस्त्रं पतति इति प्रयोगः न स्यात्। एतद्दोषवारणाय क्रिया शब्देन लक्षणे प्रविष्ट क्रिया शब्देन धात्वर्थ क्रिया एव विवक्षणीया न तु स्पन्दः ग्राह्यः। एवञ्च विभागजनक स्पन्दाश्रयत्वस्य वृक्षे सत्वेपि विभागजनक पतधात्वर्थ क्रियानाश्रयत्वस्य वृक्षे सत्वात् क्रियाश्रयत्वस्य च अभावात् वृक्षस्य अपादान संज्ञा भवति। तेन वृक्षात् वस्त्रं पतति इति प्रयोगः उपपद्यते। न भविष्यति। तद्विश्लेष शब्देन इत्यत्र वृक्षनिष्ठः यः विभागः सः विश्लेषः ग्राह्यः। एवं खलु। इदानीं तस्य विश्लेषस्य जनकः यथा पतधात्वर्थ व्यापारः वर्तते तदवत् स्पन्दः अपि वर्तते। स्पन्द कारणादेव पतनं जातं खलु। एवं वर्तते वृक्षस्य शाखायां वस्त्रम् अधिष्ठितम् अस्ति। यदि वायुवेगः जातश्चेत् वृक्षे स्पन्दः जातः। तर्हि इदानीं विभागजनक व्यापारः यथा पतधात्वर्थ व्यापारः वर्तते तदवत् स्पन्दः अपि अस्ति खलु। कुत्र? तत्र कश्चन अन्यः स्पन्दः न वर्तते। तत्र तु केवलं विभागजनक व्यापारः पतधात्वर्थ व्यापारः एव अस्ति। किं किं? हाँ, न न न इदानीं धावनं विभागं प्रति कारणमस्ति। न न विभागं प्रति विभागोत्पत्तिं प्रति धावनम् इत्युक्ते धावनानुकूल व्यापारः कारणमस्ति। अतः तादृशस्थले विभागाश्रयत्वस्य अपादान संज्ञा भवत्येव। विद्यालयात् धावति, धावतो अस्वात् पतति। अत्र अश्वनिष्ठः यः व्यापारः विभागः सः विभागः केन जन्यः वर्तते? न न न न धावनेन न। अश्वदेवदत्त उभयनिष्ठः यः विभागः सः विभागः केन व्यापारेण जन्यः वर्तते? देवदत्तनिष्ठ व्यापारः कः व्यापारः? न न न आचार्य, पतनानुकूल व्यापारः। धावतः अश्वात् देवदत्तः पतति। एवं खलु। तर्हि अत्र अश्वनिष्ठः यः विभागः सः द्विष्ठः। एवञ्च देवदत्त अश्वनिष्ठः यः विभागः सः विभागः केन व्यापारेण जन्यः वर्तते? जन्यः देवदत्तनिष्ठ व्यापारः कः व्यापारः? पतधात्वर्थ व्यापारः एव, न तु धावधात्वर्थ व्यापारः। एवं खलु। अतः विभागजनक पतधात्वर्थ व्यापारानाश्रयत्वम् अश्वे वर्तते। तस्मात् अश्वस्य अपादान संज्ञा भवति। एवं खलु। अत्रापि स्पंद शब्देन क्रिया शब्देन धात्वर्थ क्रिया एव विवक्षते। तथा सति लक्षणं किं भविष्यति? विश्लेष विभाग हेतु धात्वर्थ क्रियानाश्रयत्वे सति विभागाश्रयत्वम् अपादानत्वम्। अत्र वृक्षे विभागजनक स्पंदाश्रयत्वस्य सत्वेपि विभागजनक धात्वर्थ क्रियाश्रयत्वं न वर्तते। इति कृत्वा धात्वर्थ क्रिया विभागजनक धात्वर्थ क्रियानाश्रयत्वं वृक्षे अस्ति इति कृत्वा वृक्षस्य अपादान संज्ञा स्यादेव। एवं विद्यालयात्
अस्तु अश्वनिष्ठ व्यापारः इत्युक्ते न तदानीम् अश्वनिष्ठः स्पन्दः इति वक्तव्यं। तर्हि सः स्पन्दः यदि विभागस्य जनकः तर्हि अत्र धात्वर्थपदेन किं गृहीतम्? क्रियापदेन धात्वर्थ क्रिया एव विवक्षिता वर्तते, अन्या क्रिया नास्ति। अतः धात्वर्थ क्रिया एव अत्र क्रिया शब्देन विवक्षिता वर्तते, स्पन्दात्मिका क्रिया क्रिया शब्देन विवक्षिता नास्ति। तस्मात् अत्र वृक्षात् वस्त्रं पतति इत्यत्र वृक्षस्य अपादान संज्ञायाः अनापत्तिः न वर्तते, इत्युक्ते अव्याप्तिः नास्ति। अवगतं? भवन्तः किं पृच्छन्तः आसन्? एवं देवदत्तनिष्ठो व्यापारः विभागस्य जनकः नास्ति, अपि तु प्रसङ्गः एवमस्ति यत् न अश्वस्य तत्र विभागभेदः वक्तव्यः खलु। अत्र पर्वतात् पततः अश्वात् देवदत्तः पतति अथवा धावतः अश्वात् देवदत्तः पतति, एवं खलु। धावननिष्ठ धावनम् इत्युक्ते उत्तरदेश संयोगानुकूल व्यापारः। तदा उत्तरदेश संयोगेनापि संयोगानुकूल व्यापारेणापि विभागः जन्यः वर्तते, किन्तु सः विभागः धावन क्रियायाः कर्ता वर्तते अश्वः, एवञ्च यस्मात् विभागात् जातः इत्युक्ते देवदत्तः अश्वः यदि विद्यालयात् धावति तर्हि अश्वविद्यालय उभयनिष्ठः सः विभागः, विभागस्य दुष्टत्वात्। तस्य विभागस्य जनकः अश्वनिष्ठ धावनानुकूल व्यापार एव वर्तते, न तु देवदत्तनिष्ठ पतनानुकूल व्यापारः। यदा धावतः अश्वात् देवदत्तः पतति इति वाक्यं, तदा अत्र अश्वदेवदत्तनिष्ठः व्यापारः विभागः, तस्य विभागस्य जनकीभूतः व्यापारः वर्तते देवदत्त कर्तृक पतनानुकूल व्यापार एव। तत्रैव प्रश्नः वाक्यं केवलम् एवम् अस्ति यत् देवदत्तः धावतः अश्वात् पतति एवम् इत्यत्र यदि लोके तु एवम् अनुभवः अस्ति यत् अश्वः धावति इत्यतः सः पतति, तर्हि अश्वस्य धावनरूप व्यापारः एव विभागस्य जनकः अस्ति। नूनं जनकः वर्तते, किन्तु कस्य विभागस्य? देवदत्तनिष्ठ विभागस्य न आचार्य, देवदत्तनिष्ठ विभागस्य तु पतधात्वर्थ व्यापारः जनकः, परन्तु लोके तु अनुभवः तथा भवति। यदि अश्वनिष्ठः स्पन्दः यदि विभागस्य जनकः अस्ति तदा विभागजनक स्पन्दाश्रयत्वस्य अश्वे सत्त्वेपि विभागजनक पतधात्वर्थ व्यापारानाश्रयत्वम् अस्ति खलु। अत्र लक्षणे क्रियाशब्देन स्पन्दः न गृह्यते, अपितु धात्वर्थ क्रिया एव गृह्यते। भवतु यदि अश्वः धावति तस्मात् देवदत्तः पतति इत्युक्ते यदि देवदत्त अश्वनिष्ठौ निष्ठः यः विभागः वर्तते सः विभागः यदि अश्वस्य स्पन्दनेन जन्यः वर्तते चेत् विभागजनकः स्पन्दः अस्ति इति स्वीक्रियते, किन्तु स्पन्दाश्रयत्वस्य अश्वे सत्त्वेपि विभागजनक पतधात्वर्थ क्रियानाश्रयत्वम् अस्ति न वा? अस्ति, तेन अश्वस्य अपादान संज्ञा भविष्यति। अत्रापि प्रश्नः यत् न अत्रैव उत्तरं वदामि। अश्वनिष्ठः व्यापारः स्पन्दत्वेन परिगणयितुं शक्यते न वा? इदानीं यदा सामान्यतया अश्वः धावति तदा न पतति सः, यदि एवं स्पन्दः भवति तदा एव पतति खलु। अन्यथा यदा अश्वः धावेत् तदा सर्वदा एव पतनं स्यात्, सर्वदा तु पतनं न भवति खलु। लोकानुसारेण भवद्भिः उच्यते यदा अश्वः उपरि गच्छति नीचे गच्छति एवं अश्वस्य यदा उच्चावचस्त्वं भवति तदा एव पतनं भवति, स एव स्पन्दपदार्थः। तद् स्पन्दः तर्हि सम्यक्। अश्वः यदा स्वपादौ उपरि उत्थापयति एवं खलु, तदा
तदा एव पतनं जायते खलु। एवं यदि अस्ति धावति तदा तु पतनं न भवति। कदाचित् सः कुपितः, अश्वः कुपितः भूत्वा एवं यदि पादौ उत्थापयति तदा पतनं भवति खलु। तर्हि स एव स्पन्दः। अवगतवान्? अस्तु। अग्रे क्रिया च अत्र धात्वर्थः न तु स्पन्दः। तेन वृक्षकर्मज विभागवती वस्त्रे वृक्षात् वस्त्रं पतति इति संगच्छते। वस्तुतो नैतावत् पंचम्याः वाच्यम्। वस्तुतः न एतावत् पंचम्याः वाच्यम्। इदानीं पंचम्याः अपादानत्वमर्थः। अपादानत्वं नाम किं? तर्हि तद्विश्लेष हेतु क्रियानाश्रयत्वे सति तद्विश्लेष हेतु क्रिया तद्विश्लेषाश्रयत्वम् अपादानत्वम्। एतावत् पंचम्याः वाच्यं न वर्तते, किन्तु अपादानत्वस्य इदं स्वरूपं वर्तते। पंचम्यास्तु वाच्यं वर्तते केवलम् अवधि एव। पंचम्याः वाच्यं केवलम् अवधि एव वर्तते। एतत् अपादानत्वस्य स्वरूपं वर्तते। तत् पंचम्याः वाच्यं नास्ति गौरवात्। किन्तु अवधेः लक्षणम्। अवधेः इदं लक्षणं मात्रं लक्षणम् इत्युक्ते स्वरूप लक्षणमस्ति, न तु पंचम्याः एतादृशम् अवधि लक्षणं वाच्यं वर्तते। द्वितीयार्थोक्तरीत्या प्रयोगाति प्रसंगस्य असंभवेन वाच्यकोटो प्रवेशस्य गौरवेण असंभवात् इति तु प्रतिभाति। यथा इति तु प्रतिभाति। द्वितीयार्थ निरूपणे परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलशालित्वं कर्मत्वम् इति उक्तं खलु। तत्र परसमवेतत्व विशेषणस्य अदानेपि प्रयोगाति प्रसंगः नासीत्। एवमेव फले धात्वर्थतावच्छेदकत्व रूप विशेषणादानेपि प्रयोगाति प्रसंगः नासीत्। तस्मात् परसमवेत क्रियाजन्य धात्वर्थतावच्छेदक फलशालित्वं कर्मत्वम् इति कर्म लक्षणम् इति एतादृशं कर्मत्वं द्वितीया वाच्यतया न स्वीक्रियते प्रयोगाति प्रसंगाभावात्। तद्वत् अत्र विश्लेषे तद्विश्लेषे हेतु क्रियानाश्रयत्वे सति तद्विश्लेषाश्रयत्व रूपम् अवधित्वं पंचम्याः वाच्यं न स्वीक्रियते। केवलम् अवधिः पंचम्यर्थः। अवधेः तत् स्वरूप लक्षणम् इदं वर्तते, न तु पंचम्याः वाच्यकोटौ तद्विश्लेष हेतु क्रियानाश्रयत्वादेः प्रवेशः प्रयोगाति प्रसंगस्य अभावात्। न चैवमपि वृक्षात् स्पन्दते इति स्यादिति शङ्क्यम्। आसनात् चलितः राज्यात् चलितः इति वत्। अत्र यदि उच्यते यदा स्पन्द धातोः एव प्रयोगः अस्ति तदा तु इदानीं देवदत्तः वृक्षात् स्पन्दते इति प्रयोगः स्यात् खलु। तर्हि उच्यते ताद् प्रयोगः स्यात् इति आपत्तिः भवद्भिः दीयते। अत्र पंचमी इष्टा एव अस्ति। यथा आसनात् चलितः राज्यात् चलितः इत्यादि स्थले अपादान संज्ञा इष्टा वर्तते। तदवत् देवदत्तः वृक्षात् स्पन्दते इत्यादौ अपि वृक्षस्य अपादान संज्ञा इष्टैव वर्तते। अतः इयम् आपत्तिः नास्ति, अपितु इष्टापत्तिः वर्तते। एवं खलु। अपादान संज्ञा इष्टा वर्तते, तद्वत् देवदत्तः वृक्षात् स्यन्दते इत्यत्रापि अपादान संज्ञा इष्टैव वर्तते। एतेन पंचमी जन्यापादानत्व बोधे इदानीं तथा येषान्नये वृक्षात् स्यन्दते वृक्षात् स्पन्दते इत्यादि स्थले अपादान संज्ञा न इष्टा आसीत्, तैः अपादानत्व प्रकारक बोधं प्रति सकर्मक धातुजन्य पदार्थोपस्थिति कारणम् इति कार्य कारण भावं स्वीकुर्वन्ति स्म।
एवंच अत्र अपादानत्व प्रकारक बोधः न भवति स्म, न वा अपादान संज्ञा भवति स्म, यतोहि स्पंद धातुः अकर्मकः वर्तते। तथा च अपादानत्व प्रकारक पंचमी जन्य अपादानत्व प्रकारक शाब्द बोधम प्रति सकर्मक धातु जन्योपस्थिति कारणम, अत्र कारणम नास्ति, अतः पंचमी जन्य अवधित्व प्रकारक अपादानत्व प्रकारक वा शाब्द बोधः न भवति स्म इति केचन प्राचीनाः वदन्तः आसन्। तेषां कार्य कारण भावः अत्र न युक्तः, यतोहि अत्र पंचमी जन्य अपादानत्व प्रकारक शाब्द बोधः इष्ट एव अस्ति। तत्कार्य कारण भावः यदि उच्यते चेत् कारणं नास्ति, सकर्मक धातु जन्य पदार्थोपस्थितिः न वर्तते इति कृत्वा कारणाभावात् अत्र शाब्द बोधः एव न स्यात्। शाब्द बोधस्तु इष्यते, तस्मात् एतादृशः कार्य कारण भावः न वक्तव्यः, अपितु पंचमी जन्य अपादानत्व प्रकारक शाब्द बोधं प्रति धातु जन्य क्रियोपस्थिति कारणम् एतावत् मात्रमेव वक्तव्यम्। सा च क्रिया सकर्मक धातु वाच्या स्यात् अकर्मक धातु वाच्या वा स्यात्, यदि क्रियोपस्थिति धातुजन्य क्रियोपस्थिति वर्तते चेत् अपादानत्व प्रकारक शाब्द बोधः भविष्यति। एतेन पंचमीजन्यापादानत्व बोधे सकर्मक धातुजन्योपस्थिति हेतुत्वं स्थितेः हेतुत्वम् इति समाधानाभासः अपि अपास्तः। न चैवमपि वृक्षात् त्यजति इति दुर्वारम्। कर्म संज्ञया अपादान संज्ञया तर्हि अत्र वृक्षात् त्यजति, अत्र त्यज धात्वर्थः विभागः वर्तते खलु। तर्हि इदानीं विभागाश्रयत्वेन कर्म संज्ञापि प्राप्ता, विभागाश्रयत्वेन अपादान संज्ञापि प्राप्ता, यतोहि विभागाश्रयत्वं तु सूत्रां वर्तते, विभागजनक क्रियानाश्रयत्वम् अपि अस्ति। कर्मणि तु विभागजनक क्रियानाश्रयत्वं भवत्येव नास्ति। कर्मणि विभागजनक क्रियाश्रयत्वं तु कर्तरि अस्ति, कर्मणि न वर्तते खलु। तर्हि विभागजनक क्रियानाश्रयत्वस्य विभागाश्रयत्वस्य च अत्र सत्वात् अपादान संज्ञा स्यात्। तथा च वृक्षं त्यजति इत्यस्य स्थाने वृक्षात् त्यजति इति प्रयोगापत्तिः। तर्हि उच्यते तथा न वक्तुं शक्यते, यतोहि अत्र यद्यपि अपादान संज्ञापि प्राप्ता वर्तते, कर्म संज्ञापि प्राप्ता वर्तते, परत्वात् कर्म संज्ञया अपादान संज्ञायाः बाधः भवति। एतद् आदौ एव उक्तं खलु। यत्र विभागः धात्वर्थः भवति, फलं भवति, तत्र यद्यपि कर्म संज्ञापि प्राप्नोति अपादान संज्ञापि प्राप्नोति, किन्तु परत्वात् अपादान संज्ञां बाधित्वा कर्म संज्ञा एव भवति। तर्हि अत्रापि कर्म संज्ञैव भवति, अपादान संज्ञा न भवति। अतः वृक्षं त्यजति इत्येव प्रयोगः, वृक्षात् त्यजति इति प्रयोगः न वर्तते। किन्तु एवम् उच्यमानेपि बलाहकात् विद्योतते विद्युत्, अयमेव अस्ति खलु। बलाहकात् विद्योतते विद्युत्, अत्र बलाहक इत्यस्य अपादान संज्ञा न स्यात्। बलाहकात् विद्योतते विद्युत्, विद्योतन वि उपसर्ग पूर्वक द्वित्व धातोः यः व्यापारः तेन विभागः न जन्यते खलु। एवञ्च विभागाश्रयत्वस्यैव बलाहके अभावात् अत्र अपादान संज्ञा न स्यात् एवं खलु। तत्र अपादान संज्ञा सिद्ध्यर्थं निःसृत्य इति इत्यस्य आक्षेपः क्रियते। एवञ्च बलाहकात् निःसृत्य विद्योतते विद्युत्, बलाहक इति ज्ञायते खलु। न मेघः, सत्यं। मेघात् निःसृत्य विद्युत् विद्योतते। तर्हि अत्र निःसरण पूर्वक विद्योतन क्रियायाः वाचकः वर्तते वि उपसर्ग पूर्वक द्युत धातुः। निःसृत्य इत्यस्य अध्याहारः खलु। तर्हि बलाहकात् निःसृत्य विद्योतते विद्युत्, वि उपसर्ग पूर्वक द्युत धातु एव निस्सरण पूर्वक विद्योतने वृत्तिः वर्तते इति अग्रे यदा अपादान भेदः प्रदर्शयिष्यते तदा तत्र अपेक्षित क्रियम् इत्यतः पूर्वम् उपात्त विषयं किंचित निर्दिष्ट विषयं तथा अपेक्षित क्रियं चेति त्रिधापादान मुच्यते इति अग्रे एव अस्ति।
तत्र प्रदर्शयिष्यते निस्सरण पूर्वक विद्योतनस्य वाचकः वि उपसर्ग पूर्वक द्वित्व धातु एव वर्तते। एवञ्च इदानीं निस्सरण क्रिया विभागजनक क्रिया वर्तते एवं खलु। तर्हि विभागजनक क्रियानाश्रयत्वस्य अथ च विभागाश्रयत्वस्य बलाहके सत्वात् बलाहकस्य अपादान संज्ञा भवति। न चैवमपि वृक्षात् त्यजति इति दुर्वारं कर्म संज्ञया अपादान संज्ञायाः बाधेन पंचम्य संभवात् भ्रमात् कृते तथा प्रयोगे यदि बोधाभावः अनुभव सिद्धः तर्हि पंचमी जन्यापादानत्व बोधे त्यजादि भिन्न धातुजन्य बुद्धेः हेतुत्वं वाच्यम्। यदि भ्रमात् द्वितीया कर्तव्या आसीत् भ्रमात् केनचित् पंचमी विभक्ति कृता, पंचमी विभक्ति कृता चेत् तादृश स्थले शाब्दबोधः न भवति इति वैयाकरणानाम् आशयः। वस्तुतः लक्षणाग्रह काले भ्रमात् शक्तिग्रह कालेपि यदि द्वितीया वर्तते पंचमी वा वर्तते तावतापि शाब्दबोधः भवत्येव इति नैयायिकानां मतं वर्तते। अतएव व्युत्पत्तिवादे यदि लक्षणाग्रहः वर्तते शक्तिभ्रमो वा तादृश स्थलेपि शाब्दबोधः भवति। नीलस्य घट यदि इत्यादौ अपि यदि षष्ठी विभक्तेः प्रथमार्थे शक्तिग्रहः वर्तते स च ग्रहः भ्रमात्मको वा भवतु तदापि नीलस्य घटः इत्यस्मात् वाक्यात् शाब्दबोधः अभेद संसर्गक शाब्दबोधः भवत्येव। किन्तु अत्र यदि वृक्षं त्यजति इत्यादौ द्वितीयायाः स्थले भ्रमात् केनचित् पंचमी विभक्ति कृता तदा शाब्दबोधः यदि न नेष्यते तदा कश्चन कार्यकारण भावः स्वीकर्तव्यः। स च कार्यकारण भावः कः? पंचमी जन्य अपादानत्व प्रकारक शाब्दबोधं प्रति त्यज धातु भिन्न धातु जन्योपस्थितिः कारणम्। अत्र च तादृशं कारणं न वर्तते इति कृत्वा त्यज धातु जन्योपस्थितिः एव अस्ति खलु। वृक्षं त्यजति इत्यस्य स्थाने भ्रमात् केनचित् वृक्षात् त्यजति इति प्रयोगः कृतः। तर्हि अत्र पंचमी जन्य अपादानत्व प्रकारक शाब्दबोधः न भवति। कुतः? पंचमी जन्य अपादानत्व प्रकारक शाब्दबोधं प्रति त्यज धातु भिन्न धातु जन्योपस्थिति कारणम्। अत्र तु त्यज धातु जन्योपस्थिति एव अस्ति, त्यज धातु जन्य धातु भिन्नोपस्थिति न वर्तते इति कृत्वा अत्र शाब्दबोधः पंचमी जन्य अपादानत्व प्रकारक शाब्दबोधः न भविष्यति। बलाहकात् विद्योतदे विद्युत् इत्यादौ निःसृत्य इति अध्याहार्यं रूपं रसात् पृथक् इत्यत्र तु बुद्धिपरिकल्पितम् अपादानत्वं द्रष्टव्यम्। अत्र रूपं रसात् पृथक् अत्र यदि रस शब्दात् कारक पंचमी अपेक्षिता अस्ति तथा सति बुद्धिपरिकल्पितम् अपादानत्वं ग्राह्यम्। अन्यथा पृथक् विनानाभिस्तृतीयान्यतरस्याम् इति सूत्रेण विकल्पेन तत्र पंचमी विभक्ति सुतरामेव भविष्यति, किन्तु सा पंचमी उपपद पंचमी अस्ति। यदि कारक पंचमी अपेक्षते तथा सति बुद्धि परिकल्पितम अपादानत्वं ग्राह्यम्। बुद्धि परिकल्पितम अपादानत्वं नूनं ग्राह्यमेव। अन्यथा मथुरा पाटलीपुत्रेभ्यः आढ्यतरा इति भाष्ये प्रयोगः वर्तते। मथुरा पाटलीपुत्रेभ्यः आढ्यतरा इति प्रयोगः न स्यात्। यतोहि मथुरा पाटलीपुत्रेभ्यः आढ्यतरा इत्युक्ते विभागाश्रयत्वं पाटलीपुत्रे वक्तव्यं खलु। विभागश्च संयोगपूर्वक एव भवति। कदाचिदपि पाटलीपुत्र मथुरा इत्यनयोः मध्ये विवाह संयोग एव नासीत्। संयोगः एव नासीत् चेत् विभागः कथं भविष्यति? विभागस्य जन्यत्वाभावे च विभागाश्रयत्वस्य पाटलीपुत्रे अभावात् तस्य अपादान संज्ञा न स्यात्। अतः भगवान् भाष्यकारः वदति यत् अत्र वास्तवः संयोगः अथवा वास्तव विभागाश्रयत्वं न वर्तते, किन्तु बुद्धि परिकल्पितं बुद्धौ यः बौद्ध पदार्थः वर्तते पाटलीपुत्र पदार्थः, बौद्ध पदार्थः अस्ति मथुरा पदार्थः, तयोः संयोगः अपि अस्ति, तयोः विभागः अपि वर्तते। तर्हि बुद्धि परिकल्पितं विभागाश्रयत्वम् आदाय पाटलीपुत्रस्य अपादान संज्ञा एवञ्च बुद्धि परिकल्पितं विभागमादाय भगवता भाष्यकृता
ध्रुवम अपाये अपादानम इति सूत्रम अतिरिच्य अन्यानि सर्वाण्यपि अपादान संज्ञा विधायकानि सूत्राणि प्रत्याख्यातानि वर्तन्ते भाष्ये। तदा रूपम रसात् पृथक् इत्यत्रापि बुद्धि परिकल्पितं विभागाश्रयत्वम् आदाय रस पदार्थस्य अपादान संज्ञा एवंच अपादाने पंचमी इति सूत्रेण पंचमी विभक्तिः साधनीया। तथा च रूपम रसात् पृथक् घटात् पटः भिन्नः इत्यादि स्थले बुद्धि परिकल्पितं विभागाश्रयत्वम् आदाय अपादान संज्ञा ज्ञेया। पृथक् विनेति पंचमी वा बा इत्यनेन यदि उपपद विभक्ति भवति चेत् साक्षात् सूत्रमेव वर्तते। पृथक् विनानाभिस्तृतीयान्यतरस्यां विकल्पेन तृतीया भवति खलु। पृथक् शब्द योगे पंचमी अपि भवति तृतीया अपि भवति। तर्हि अत्र पृथक् शब्द योगः वर्तते रूपं रसात् पृथक् इति। पृथक् शब्द योगे उपपद पंचमी विभक्ति भविष्यति। तदा रूपं रसात् पृथक् घटः पटात् पृथक् इत्यादि प्रयोगानां सिद्धि भविष्यति। बुद्धि परिकल्पितम् अपादानत्वं कदा ग्राह्यं यदा कारक पंचमी अपेक्षते तदा। यदा उपपद पंचमी अपेक्षते तदा तो बुद्धि परिकल्पितम् अपादानत्वं न ग्राह्यम्। एवं इदानीं साक्षात् अपादानत्वम् एव अतिदिश्यते। विभाग बुद्धि परिकल्पितम् अपादानत्वं विभागाश्रयत्वम् इत्युक्ते बुद्धि परिकल्पितं सर्वमपि अस्ति। विश्लेष हेतु क्रियानाश्रयत्व विशिष्ट विश्लेषाश्रयत्वं सर्वमपि बुद्धि परिकल्पितं वर्तते। अतः तस्य अतिदेशः भवितुमर्हति। यदि विश्लेष जनक क्रियावाचक धातोः प्रयोगः स्यात् तदा तु बुद्धि परिकल्पितस्य अपादानत्वस्य ग्रहणे प्रयोजनमपि न वर्तते खलु। तदानीं प्रयोजनमपि नास्ति न वर्तते। अतएव बुद्धि परिकल्पितम् अपादानत्वं स्वीकृतं खलु। बुद्धि परिकल्पितम् अपादानत्वम् इत्युक्ते विश्लेष हेतु क्रियानाश्रयत्व विशिष्ट विश्लेषाश्रयत्व रूपम् अपादानत्वं बुद्धि परिकल्पितं वर्तते। एवं खलु। हाँ इदञ्च निर्दिष्ट विषयं किंचित् इदम् अपादानत्वं त्रिविधम्। निर्दिष्ट विषयं किंचित् उपात्त विषयं त्रिधा अपादानम् उच्यते। निर्दिष्ट विषयम् अपादानम् उपात्त विषयम् अपादानम् अपेक्षित क्रियञ्च अपादानम्। निर्दिष्ट विषयम् अपादानम् इत्यस्य अर्थः यत्र धातुना साक्षात् गतिः निर्दिश्यते तादृश स्थले निर्दिष्ट विषयम् अपादानं भवति। यथा ग्रामात् आयाति अत्र आङ् उपसर्ग पूर्वक इण धातुना साक्षात् गतिः निर्दिश्यते। तस्मात् अत्र गतिजन्यः यः विभागः तदाश्रयः अपादानं निर्दिष्ट विषयम् अपादानं कथ्यते। उपात्त विषयम् इत्युक्ते यत्र तु गतिः साक्षात् न निर्दिष्टा वर्तते अपितु यत्र विभाग जनक क्रिया विभाग जनकः यह विभागः जनकं तज्जनकीभूता या क्रिया सा क्रिया क्वचित् विशेषणतया भासते। विभाग जनक क्रिया अन्यस्यां क्रियायां क्वचित् विशेषणतया भासते। तादृश स्थले अपादानम् उपात्त विषयं भवति। यथा बलाहकात् विद्योतते विद्युत् अत्र विभाग जनकीभूता क्रिया निस्सरण क्रिया सा क्रिया विद्योतन क्रियायां विशेषणतया भासते इति कृत्वा अत्र बलाहक रूपं यत् अपादानं वर्तते तद् अपादानम् उपात्त विषयम्। एवं खलु। अपेक्षित क्रियम् इत्यस्य अर्थः कुतो भव यत्र अपेक्षिता क्रिया यस्य अपादानस्य तत् अपेक्षित क्रियम् अपादानम्। अपेक्षिता क्रिया यस्य अपादानस्य तत् अपेक्षित क्रियम् अपादानम्। कुतो भवान् पाटलीपुत्रात् तर्हि कुतः पाटलीपुत्रात् कुतो भवान् अत्रापि क्रिया अपेक्षिता वर्तते। पाटलीपुत्रात् आगतोऽस्मि पाटलीपुत्रात् अहम् अस्मि अत्रापि क्रिया अपेक्षिता वर्तते। एवंच अपेक्षिता क्रिया
यस्य अपादानस्य तद अपादानम अपेक्षित क्रियम अपादानम इति भवति इति अपादानस्य त्रैविध्यम। इदञ्च निर्दिष्ट विषयं किंचित् उपात्त विषयं तथा अपेक्षित क्रियं चेति त्रिधापादानम् उच्यते इति वाक्यपदीया त्रिविधम्। यत्र साक्षात् धातुना गतिर्निर्दिश्यते तन्निर्दिष्ट विषयम्। यथा ग्रामादायाति यथा देवदत्ता विद्यालयात् गच्छति इति निर्दिष्ट विषय। यत्र धात्वन्तरार्थाङ्गम् यत्र धात्वन्तरार्थाङ्गम् स्वार्थं धातुः आह स्वार्थं धातु आह तत् उपात्त विषयम्। तर्हि अत्र धात्वन्तरं वर्तते विद्युत् न बलाहकात् विद्युत्ते विद्युत् खलु। तर्हि यत्र धात्वन्तरं विशेषणं भवति धात्वर्थे, धात्वन्तरं विशेषणं भवति धात्वर्थे। तर्हि धात्वन्तरं वर्तते निस्सरणं तद् विशेषणं भवति विद्योतने इति कृत्वा यत्र विभागजनक व्यापारः व्यापारान्तरे विशेषणं भवति तत्र उपात्त विषयम्। अत्र विभागजनकः व्यापारः विद्योतन रूपः व्यापारः न वर्तते, निस्सरण रूप एव व्यापारः। तर्हि विभागजनक व्यापारः निस्सरण रूपः व्यापारः सः व्यापारः अन्यत्र विद्योतन क्रियायां विशेषणं भवति इति कृत्वा बलाहकात् विद्योतते विद्युत् इत्यत्र बलाहक इति अपादानम् उपात्त विषयं वर्तते। निस्सरणांगे विद्योतने द्युतिः वर्तते। निस्सरण पूर्वक विद्योतने द्युतिः वर्तते। अत्र अध्याहारः कुतः क्रियते तर्हि उच्यते अध्याहारः न अपितु अत्र वि उपसर्ग पूर्वक द्युत धातो एव निस्सरण पूर्वक विद्योतने वृत्तिः शक्तिः वर्तते। अपेक्षिता क्रिया यत्र तद अन्त्यम्। यथा कुतो भवान् पाटलिपुत्रात् अत्र आगमनम् अर्थम् अध्याहृत्य अन्वयः कार्यः। कुतो भवान् पाटलिपुत्रात् अहम् आगमम् एवमस्ति खलु। आगच्छं वा लुङ्लकारे आगमम् लङ्लकारे आगच्छं वा। तर्हि क्रियायाः अध्याहारं कृत्वा एतादृशस्थले बोधः भवति। तर्हि अपेक्षित क्रिया अपादानम् इत्युक्ते कारकमस्ति, तस्य कारकस्य कस्याञ्चित् क्रियायाम् अन्वयः करणीयः खलु। यदि क्रियायाः अध्याहारः न क्रियते चेत् तस्य कारकत्वमेव न उपपद्येत, किञ्च निराकाङ्क्ष अर्थबोधोऽपि न भवति। तस्मात् क्रियायाः अध्याहारः आवश्यकः। कुतो भवान् पाटलिपुत्रात् अहम् आगतः इत्यादि आगमन क्रिया आगमनादि क्रियावाचक शब्दानां प्रयोगं कृत्वा अत्र कारकत्वोपपत्तिः एवञ्च निराकाङ्क्ष अर्थबोधश्च जननीयः। उद्देश्यं चतुर्थ्यर्थः। चतुर्थी महाराज जी पंचमी समाप्ता। न एतत् सर्वं तु अहं समाप्य इव गमिष्यामि, चिन्ता नास्ति। तर्हि अस्तु, एकवादनम् अस्ति। भिन्नं वर्तते एवं। प्राचीनं लक्षणं किम् आसीत्, नवीनानं किं लक्षणं? विभाग अन्यः कीदृशोऽपि भेदः न वर्तते, विभागाश्रयत्वमस्ति खलु। तर्हि प्राचीनानान्नये केवलं विभागाश्रयत्वं, नवीनानान्नये धात्वर्थ विभागाश्रयत्वं। यतोहि तेषान्नये यत्र विभागजनकः संयोगः वर्तते तेषान्नये विभागः धात्वर्थ एव वर्तते, विभागः धात्वर्थ एव अस्ति। अतः सामान्यतया पतधात्वर्थः विभागजनक संयोगः एवं खलु। तर्हि विभागः धात्वर्थः वर्तते। तथा च विश्लेष हेतु क्रियानाश्रय प्रकृत धातु उपात्त प्रधानीभूत व्यापार जन्य विभागजनक व्यापारानाश्रयत्वे सति प्रकृत धात्वर्थ विभागाश्रयत्वं नव्यानान्नये
अपादानत्वम् प्राचीनानान्नये तु विभागः धात्वर्थ फलं न वर्तते इति कृत्वा सामान्यतया विभागाश्रयत्वम् इति वदन्ति। धात्वर्थ भेदेन अत्र लक्षण भेदः अन्यः कोऽपि भेदः न वर्तते। एवं खलु? तर्हि अस्तु, सायंकाले मिलामः। हाँ। शांति शांति ओम सत रामकृष्णार्पणमस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्।